सभासदः तानिन्द्रियावतः कुरु सर्वमायुर्वासदाम् सर्वेभ्यः श्रीवैष्णवेभ्यो भगवद्भागवतोत्तमेभ्यो आचार्येभ्यो नमो नमः। अशेषे हे परिषदे भवत्पादमूले मया समर्पिताम् इमधनाथस्वामिनः कृपाकटाक्षधारेण प्रतिष्ठापनाचार्य उभयवेदान्तप्रवर्तकाचार्याणाम् आध्यक्ष्ये नवनिर्मिता श्रीलक्ष्मी वैकुण्ठनाथस्वामिनः दिव्यस्य भव्यस्य मन्दिरस्य प्रतिष्ठा सांगोपांग प्रतिष्ठा महोत्सवाख्यं तत्परंपरायाम् आगतानां च सर्वेषां जीयर्स्वामिनाम् अन्येषां च आचार्यपदे अधिष्ठितानां च सर्वेषां भगवद्भागवतोत्तमाचार्याणां च सान्निध्ये भगवतः नूतनालय प्रतिष्ठा कर्म पंचदिवसीय महाप्राण प्रतिष्ठा कर्मांगम अद्य भगवदनुज्ञा पुरस्सरं हरण कर्म कर्तुं योग्यता